व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोश प्रतीकासनं निश्यामि तस्यान्तेनाबलमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगं शिलाभिस्तो लम्भत्याकोशसन्निसूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चे विश्वतोमुखः सोऽग्रबुद्धमचिन्निष्टन्नाहारामजरः कविः तिर्यघोर्ध्वमदस्यायीरस्मयन्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अनीयोर्ध्वा व्यवस्थितः नीलतो यतमध्यस्था विद्युल्लेखे भभास्वरा नीवारसूका वक्तन्वी पीताभास्वत्यनूपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः सोऽक्षर परमस्वराट् हृदयं सत्यं परब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। यज्ञपतये दैवीः स्वस्तिरस्तुनः स्वस्तिर्नो वशेभ्यः ऊर्ध्वं जिगातु शान्तिः। ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः पुरुष एवेदं सर्वम् यद्भूतं यक्षभव्यम् उदाम्रोदत्वशेषानः यदन्येनाद्यज्ञः सर्वहुतः